हर्याष्टकम्। हरिर्हरति पापानि हरिर्हरति पापानि दुष्टचित्तैरपि स्मृतः दुष्टचित्तैरपि स्मृतः अनिच्छयापि संस्पृष्टो दहत्येव हि पावकः स गंगा स गया सेतुः स काशी स च पुष्करम् जिह्वाग्रे वर्तते यस्य हरिरित्यक्षरद्वयम् वारणास्यां कुरुक्षेत्रे नैमिसारण्य एव च यत्कृतं तेन येनोक्तं हरिरित्यक्षरद्वयम् पृथिव्यां यानि तीर्थानि पुण्यान्यायतनानि च तानि सर्वाण्यशेषाणि हरिरित्यक्षरद्वयम् गवां कोटिसहस्राणि हेमकन्यासहस्रकम् दत्तं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम् ऋग्वेदो अथ यजुर्वेदः सामवेदोऽप्यथर्वणः अधीतस्तेन येनोक्तं हरिरित्यक्षरद्वयम् अश्वमेधैः महायज्ञैः नरमेधैस्तथैव च इष्टं स्यात्तेन येनोक्तं हरिरित्यक्षरद्वयम् प्राणप्रयाणपाथेयम् संसारव्याधिनाशनम् दुःखात्यन्तपरित्राणम् हरिरित्यक्षरद्वयम् बद्धपरिकरस्तेन मोक्षाय गमनं प्रति सकृदुच्चारितं येन हरिरित्यक्षरद्वयम् हर्याष्टकमिदं पुण्यं प्रातरुत्थाय पठेत् आयुष्यं बलमारोग्यं यशो वृद्धिश्रियावहम् प्रह्लादेन कृतं स्तोत्रं दुःखसागरशोषणम् यः पठेत् स नरो याति तद्विष्णोः परमं पदम्